कृतमापो नमाप सम्राडापो विराडाप स्वराडाप छन्दागस्यापो ज्योतिगस्यामृत्यमाप सर्वा देवता आपो भूर्भुवस्वरापवो इमे वर्णश्रुतिः अद्यादवया त्वामसुरागे तत्त्वायामि ब्रह्मणा उन्नमानदाशास्तेजमानो विद्भिः अहेदमानो नेह भवद्गं समानाय प्रभोषेवि अस्मिन् कुम्भे दृढेतावन् वर्णं पुण्डरीकाक्षं ध्यायामि आवाहयामि आश्रम समर्पयामि ओम सहस्रशीर्षा वृषः सहस्राक्ष सहस्रपादे सभोम विश्वभृत्पाद्यष्टदशाङ्गुलं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् हिरण्यवर्णां हृणीं स्वर्णरथसजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावः ओं महादेव्यै च विद्महे विष्णुभट्टै च धीमहि तन्नो लक्ष्मी प्रचोदयात् यस्मिन् कुम्भे लक्ष्मीनारायण देवतां ध्यायामि आवाहयामि आसमर्पयामि अष्टाविंशति नक्षत्र देवताः ध्यायामि आवाहयामि आसमर्पयामि अवाहयामि सर्वाभ्यो देवताभ्यो महान्तर्पयामि राजयोपयामि मुखे आसमर्पयामि स्नापयामि शान्तहासमर्पयामि ओम भगवत् स्वाहा अवाहयामि सर्वाभ्यो देवताभ्यो महाकदली समदेव्यामः स्वाहा ब्रह्मणे स्वाहा कदली देव्यामि ताम्बूलं नमस्कारान् अक्षतान् समर्पयामि। ओम दत्विष्णु परम वृंदाव चंद्रोरेहादियदिक्रारुनिकृष्टादारनिबोधा युवागं दत्तं देविष्णोर्यपरमं पदं आवाहयामि सर्वाभ्यो देवताभ्यो नमः कर्पूरनिराजनन्दध्यायामि दिव्यज्योति रक्षान्धारयामि नमस्करोमि। अन्येष्विचारिचूर्णं स्तम्भे अवतारतमन्यद्धं लक्ष्मीन समं शरणं प्रपद्ये अहो विवेकावशीलमध्ये कृपावशात् कल्पिसन्निधानं लक्ष्म्यात्मालिङ्गवाभागं लक्ष्मीन समं शरणं प्रपद्ये श्रीमान् वेङ्कटनाथार्य कवितार्केशरे वेदान्ताचार्यवर्यो मे सन्निधत्तां सदागते गुरुभ्यः गुरुभ्यश्चर्मो भागवते महे वैमहे तत्राद्यो दम्पते जगताम्पते स्वशेषभूतेन प्रजातैः सर्वपरितैः विधातुं प्रीतमात्मानं देवः प्रक्रमणेश्यं शुक्लां भुरं विष्णुं शशिवर्णं तुभुजं प्रसन्नप्रदं ध्यायेत विघ्नोपशान्तये यस्य द्वोत्राद्यापादित्यावसदं विघ्नं नित्यनिषादं विश्वक्षेणं तमाश्रये हरिओं दशरे श्री गोविंद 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 अश्य श्री भगवतः महावतस्य विष्णुराज्ञा वर्तमानस्याद्य ब्रह्मणः देवरात्रे श्रीचतुराकल्पे वैवस्वमन्वन्तरे कलियुगे सरिपादे जम्बुद्वीपे भारतवर्षे भरतखण्डे ताब्दे मेरोः दक्षिणे पार्श्वेऽस्मिन् वर्तमान व्यावहारिकानां प्रवादीनां श्रीमन्त्राणां मध्ये क्रोधिनां वत्सरे दक्षिणायने वर्षऋतौ कन्यामासे कृष्णशुक्लपक्षे चतुर्थ्यां शवयुतौ वासरः वासरस्तु भानुवासयुक्तायां विशाखानक्षत्रयुक्तायां विष्णुयोगविष्णुकर्ण शुभयोग शुभकर्ण एवं गुणविशेषविष्ठायामस्यां शवयुतौ श्रीभगवदाज्ञया श्रीमन्नारायण प्रीत्यर्थं गोत्रोद्भवस्य श्रीवत्सगोत्रोद्भवस्य आश्लेषानकृत्यगणरासो जातस्य हरिकृष्णनामधेयस्य यजमानस्य कुटुम्बानां सकुटुम्बानाम् एतेषां सर्वेषां महाजनानां कुटुम्बानाम् आयुरारोग्यैश्वर्याणाम् अभिवृद्ध्यर्थं सर्वादिशदान्त्यर्थं सर्वाभिवृद्ध्यर्थं समस्तमङ्गलाभाप्यर्थं वेदोक्तमायुषः अभिवृद्ध्यर्थं विजयराजमानस्य कुटुम्बस्य दिव्या भौमान्तरिक्षादयो उत्पादनुस्वप्नानुस्सकलनिश्चिन्तनदुष्केतुवर्तपरैः कृता क्रियमाण करिष्यमाण मंत्र यंत्र तंत्र आभिचार विषचूर्ण प्रयोगस्तंभनोच्चारण जनित उपद्रव निवृत्त्यर्थं रवि अंगारक शुक्र सोम श्रीश्चर राहु केलचौरवशात् आदित्यादीनां नवानां ग्रहाणां शुभम् आनुकूलता सिद्ध्यर्थं ये ग्रहाः स्वस्थाने स्थिताः ये ग्रहाः स्वैतरस्थाने स्थिताः श्रेषां ग्रहाणाम् अत्यन्त अतिसहित शुभ फलप्रदायकं विजयराजमानस्य जन्मदिने जन्मनक्षत्रे समस्त दोष परिहार सिद्ध्यर्थं येभिः श्रीवैष्णवैः सह अन्योन्य साहाय्येन आदित्यादिनवग्रह समेत महागणपति तथा
सुदर्शन समेता नारसिंहता लक्ष्मी कुबेर तथा धन्वंतरि हवनम् आचार्यरूपेण ऋत्विग्मुखेन चकारयिष्ये। ओम स्तंदिनं कल्पयित्वा राजे पुरगस्तं दक्षिणारम्भमालिके ततो देवप्रसग्गस्तं पश्चिमारम्भमालिके वागरक्ष्य तनं नैरत्यामस्यावस्या भूर्भवस्वरोमिति किं निष्ठाप्य येन जोदग्धोर्दभ्यापुत्रः ओम आदित्येनन्यस्वादन्यस्वादन्यस्वा देवं विदप्रसुवाम् अस्मिन्ने सुदर्शनादिहवनकर्मणि ब्रह्मन् यद्ममाधास्ये भूमाधस्वा यद्ममूलं परामर्स्या प्रजापतिं मनसा ध्यायन्नाघारो वाघारयति वायव्यादाग्नेयान्तं प्रजापतिर्नमानि नित्यादीशानान्तमिन्द्रायतिर्नमां मध्ये अग्नेये स्वाहा अग्नेर्नमां सोमाय स्वाहा सोमाय धन्नाम मध्ये अग्नेये स्वाहा अग्नेर्नमां भूर्भुवस्व स्वाहा प्रजापतय इदं न मम ओम गणानः अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्वन्नोदविसेदादग्ध स्वाहा ओम गणानः अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्वन्नोदविसेदादग्ध स्वाहा ओम गणानः अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्वन्नन् मधुरस्येधारक स्वाहा ओम गणानां अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रत्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन् मधुरस्येधारक स्वाहा ओम गणानां अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रत्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन् मधुरस्येधारक स्वाहा ओम गणानां अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रत्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन् मधुरस्येधारक स्वाहा ओम गणानां अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रत्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्वन्नन् मधुरस्येधारक स्वाहा ओम गणानां अन्त्वा गणपतिं ममामहे कविं कवीनां वस्त्रत्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्वन्नन् मधुरस्येधारक स्वाहा मम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये बालावरदर्वदनं मेघवाणि स्वाहा स्वाहा ह्रीं क्लीं ग्लौं गं गणपतये बालावरदर्वदनं मेघवाणि स्वाहा स्वाहा ह्रीं क्लीं ग्लौं बालावरदर्वदनं मेघवाणि स्वाहा स्वाहा ह्रीं क्लीं ग्लौं गं बालावरदर्वदनं मेघवाणि स्वाहा स्वाहा विद्महे वक्रतुण्डाय तन्नो दन्ते प्रचोदयात् स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय तन्नो दन्ते प्रचोदयात् स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय तन्नो दन्ते प्रचोदयात् स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय तन्नो दन्ते प्रचोदयात् स्वाहा महागणाधिपते नमः वल्लभ महागणपति प्रसाद बल सिद्धिरस्तु ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो यावनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो यावनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो यावनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो याति वनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो याति वनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो याति वनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो याति वनावस्यं स्वाहा ओम सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो याति वनावस्यं स्वाहा सत्येन रजसा वर्तमानो देशेन मृतं मत्यञ्च हिरण्येन देवो याति वनावस्यं स्वाहा अग्निहोत्रं मणिमे होतारं स्वेदं सेज्ञसुतं स्वाहा गात्रोद्राय पदे जय वीरुष्टवाय पदे रोचे भ्रन्तवं हृदे स्वाहा यजमानस्य देवता प्रत्यति देवता सहित सूर्यग्रहानुकूल्यता फलसिद्धिरस्तु ओम आप्याय स्वयं देशस्वस्त्यं भावा सिंहदे स्वाहा ओम आप्याय स्वयं देशस्वस्त्यं भावा सिंहदे स्वाहा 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 आप्याय स्वयं देशस्वस्त्यं भावा सिंहदे स्वाहा
आप्याश्रेयदेशस्वष्टिं भवाभासङ्गते स्वाहा आप्याश्रेयदेशस्वष्टिं भवाभासङ्गते स्वाहा समेदेशस्वष्टिं भवाभासङ्गते स्वाहा अस्मेदमाब्रवीदन्तर्विश्वार्धेजाग्यञ्च विश्वभवामसुसमेधे स्वाहा गौरी मातृनानक्षत्रे कवदेवदेशादुष्पदेष्टापदे रवदे भवदे सहस्राक्षराब्रह्मण्यमन् देवता प्रत्यति देवता सहित चंद्रग्रहानुकूल्यता फल सिद्धिरस्तु ओम अग्निर्मोर्थादवक्रपतिव्यायम् अपागुं रेदाग्नि निर्मते स्वाहा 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 श्रवणार्धवाक्षराणि वेषमेच्छार्थप्रभा स्वाहा क्षेत्रसत्यनारायकं विदेनेव यामसे गामस्त्वं लोकयित्वासुरामराधेशे स्वाहा देवता प्रत्यति देवता सहित अंगारकग्रहानुकूल्यता फल सिद्धिरस्तु उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वा पितरैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वा निवारणवातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा उद्भद्य स्वाग्नेयप्रजाग्यनुष्ठावोते यथार्यञ्चावरकण्डकस्वात्रैवारन्दातागं सहेतैदन्तवेदज्ञ स्वाहा इदं कृष्णविचक्रमे त्रेधादेवतं समूढस्य वागं सुरे स्वाहा कृष्णो रदानं विष्णो विष्णो स्वप्ने स्वा विष्णो स्योद विष्णो ध्रुवद्वेष्णो विष्णो देवता प्रत्यति देवता सहित बुधग्रहानुकूल्यता फल सिद्धिरस्तु बृहस्पते आदिमाद्विभादकवज्रेशो यद्देदगच्छवदत्तप्रजातस्मादुरन्तेषु तक् स्वाहा बृहत्तिग्रहायदन्नामा बृहस्पते आदिमाद्विभादकवज्रेशो यद्देदगच्छवदत्तप्रजातस्मादुरन्तेषु तक् स्वाहा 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 आदिमाद्विभादकवज्रेशो यद्देदगच्छवदत्तप्रजातस्मादुरन्तेषु तक् स्वाहा ज्ञानं प्रथमं रस्तावधि मदस्वरुचो वेद आवाहद्वज्ञामासवेत्तादश्यामदश्य स्वाहा देवता प्रत्यति देवता सहित बृहस्पति ग्रहानुकूल्यता फल सिद्धिरस्तु ओम शुक्रन्ते अन्यजनन्ते अन्यक्षरोपे हरि ज्योतिरादे विश्वाजिमाजा विश्वधावत्रादे भुजनिरागतु स्वाहा शुक्रन्ते अन्यजनन्ते अन्यक्षरोपे हरि ज्योतिरादे विश्वाजिमाजा विश्वधावत्रादे भुजनिरागतु स्वाहा
शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा शुक्रन्ते अन्नितरन्ते अनुशरोपेहने ज्योतिवादे विश्वाजमाजाविस्भावोद्रादे मुशनिवाग्रत्व स्वाहा इंद्राणि मासुरासपत्नी महस्वम्नह्यस्यावददावदेव स्वाहा इंद्राण्यौषधस्परिहवामहेन्द्रेभ्यः स्वागवस्तु केवल स्वाहा देवता प्रत्येक देवता सहित शुक्र ग्रह अनुकूल्यता फल सिद्धिरस्तु शन्नो देवी वृष्टयावो भवन्तु वेदये एषयोर् विश्ववन्तु स्वाहा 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 प्रजापतिर्देवान्यो विश्वाजातानि परिता बहुवात्कामात्यनुहतन्नो वेगस्यां योरीरां स्वाहा यमप्रस्तरवाखिलेदाङ्गिरामृतसंविधानः त्वामिन्ताग्र्यस्वाहन्ते नारायणभिषामायस्व स्वाहा देवता प्रत्येक देवता सहित शनैश्चर ग्रह अनुकूल्यता फल सिद्धिरस्तु कयानश्चित्रा भवदोति हृदा सखा आकयादिश्चयावता स्वाहा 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 आयंगो विश्वरक्तवेदं मातरं पुनः आदरं च प्रियं स्वाहा नमोत्वर्तेभ्यो ये केदधरीमनो ये अंतरिक्षे विवेभ्यः सत्तेभ्यो स्वाहा देवता प्रत्येक देवता सहित राहु ग्रह अनुकूल्यता फल सिद्धिरस्तु केतं गृह्णन् केतवेपेशो मर्या अपेशे समुद्रजायथा स्वाहा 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 देवानां पदवेखवीरां शत्राणां हिजालिकानां सेनागभ्रारागस्वेतरमराधाकं सोम पवित्रमत्यद्रेवं स्वाहा चतुर्त्रयत्रन्यन्तपस्पे चित्रच्छत्रन्तमं योधां चन्द्रं रयं वरवीरं बृहन्तं चन्द्रन्द्रावृणोदयवत्स स्वाहा देवता प्रत्येक देवता सहित हेतुगुण अनुकूल्यता फल सिद्धिरस्तु आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिश्च राघवे केतवे नमो नमः स्वाहा आदित्यादीनां नवानां ग्रहाणां अत्यंत अनुकूल्यता फल सिद्धिरस्तु ओम श्री ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीन्द्रवल्लभाय वराय परमपुरुषाय परमात्मने यंत्र तंत्र औषधस्त्र शस्त्राणि संहर संहर मृत्योर्मोदय मोदय भगवते महासुदर्शनाय दीप्त्रे ज्वालावरीताय भवतिक्षोभयनाय पद्ब्रह्मणे रञ्जोतिषे सहस्रारोहणाय विद्महे महाज्वालाय नक्षत्रं गौर्यात् स्वाहा हितराजाय तन्नमः ओम श्री ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीन्द्रवल्लभाय वराय परमपुरुषाय परमात्मने कर्म मंत्र यंत्र तंत्र औषधस्त्र शस्त्राणि संहर संहर मृत्योर्मोदय मोदय भगवते महासुदर्शनाय
సుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ వరోషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి ఓం మోదయ నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ పరమపురుషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి ఓం మోదయ నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ పరమపురుషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి ఓం మోదయ నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ వరోషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ పరమపురుషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి స్వాహ సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ వరోషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి ఓం మోదయ నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం శ్రీ హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోవిందవల్లభాయ వరాయ వరోషాయ పరమాత్మనే పరకర్మ మంత్రయంత్ర తంత్ర ఔషధాస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోతి మోదయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్త్రే ज्वालावलीदास्मदिक्षोपरिराहिं पट्टुम्बरेवरञ्जोजयहस्रारं సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి సుదర్శనాయ హైద్రాజాయ తన్నమః ఓం క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం వజ్రకావిద్మహే ధీమహి తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ ఓం తన్నమః క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం వజ్రకావిద్మహే తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ ఓం తన్నమః క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం వజ్రకావిద్మహే తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం తన్నో తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ ఓం తన్నమః క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఓం క్షౌ ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుముత్తరనమామ్యహం తన్నో నారసింహ ప్రచోదయాత్ స్వాహా లక్ష్మీ నృసింహాయ తన్నమః ప్రసాదఫలసిద్ధిరస్తు తథాస్తు. ఓం సోమోధేనం సోమో అర్బంతవాదం సోమో వీరం కర్మణ్యం ధాదు ధాదన్యం సత్యగం దవేనం దుష్మణం
योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो मम ओम सोमो धीरगं सोमो अर्वन्तमादं सोमो धीरं कर्मण्यं दधातु दादन्यं दत्तगो वेगं दुष्टवनं योदादस्मै यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् स्वाहा कुबेराय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी श्री प्रचोदयात् श्री नमः स्वाहा महालक्ष्म्याय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो ओम मम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो मम ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी श्री प्रचोदयात् श्री नमः स्वाहा महालक्ष्म्याय तन्नो मम ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री श्री नमः स्वाहा महालक्ष्म्याय तन्नो मम यजेषां लक्ष्मी कुबेरप्रसादेन धनकनकवस्तुवाहनानां पदे पदे अभिवृद्धिरस्तु अस्तु ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो ओम मम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो ओम मम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम ओम धन्मनागा धन्मना इंद्रिय धन्मना देव्रा समदोदयेमा धनुष्यत्रारकामिंगुला धन्मना सर्वा प्रचोदयेमा वासुदेवाय विद्महे वैद्यराजाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् स्वाहा धन्वन्तरि महाविष्णवे तन्नो मम एतेषां कुटुम्बानां धन्वन्तरिप्रसादेन आरोग्यतथागता सिद्धिरस्तु अस्तु ओम
भूस्वाहा पूर्वोक्तविशेषण विशिष्टाय मदा संकल्पित प्रकारेण अद्य होमान्ते स्विष्टकृष्णवनं घोषयामि अभिधत्ना विश्वादेवना विश्वावरुणः पुन्तां दन्धाय ज्योतिष्पत्ये विदरन्नाय स्वाहा आग्नेये स्विष्टकृतये तन्नमः स्वाहा पूर्वोक्तविशेषण विशिष्टाय मदा संकल्पित प्रकारेण अद्य होमाङ्गकर्मणि मध्ये संभावित मंत्रतंत्र विधि विपर्याप्त नूनादोद सकल दोष प्रायश्चितार्थं सकल लोक प्रायश्चितार्थे तिलाहरण होमं घोषयामि ओम शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः तन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायोदेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि तं वदिष्यामि नित्यं वदिष्यामि तन्नामवतु तद्भक्तारमवतु ओम शांति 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 स्वाहा शान्त्याय तन्नमः भद्रं कर्णे विश्वयामदेवाः भद्रं पश्ये भाक्षमनिर्यत्राः तवे रंगे दुष्टवागं दस्पनामहे हृदयमनेमहितं विदाहोत्तरेन्द्रावस्तस्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ताक्षोरिष्टरेमिहुत्तरावृत्तददातु ओम शांति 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 स्वाहा शान्त्याय तन्नमः सहना भवतु सहनो भवन्तु धावीर्यं कर्वावहै तस्मिन्नावधीर्त्वामित्विषावहै ओम शांति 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 शान्त्याय तन्नमः तत्संयोरावृणीमहे गातुं यज्ञौ ते देवी सुस्त्रस्त्रमास्त्रमांशेभ्यः भवतं जगातवेयं शन्नो अस्त्वद्रुपदेः संजुष्पदे ओम शांति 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 स्वाहा शान्त्याय तन्नमः शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः तन्नो विष्णुर्विक्रमो ब्रह्मणे नमस्ते वायोदेव प्रत्यक्षं ब्रह्मादि त्वामेव प्रत्यक्षं ब्रह्मवादिशं सत्यमवादिशं तन्नामामि तद्भक्तारमाविदाभीन्नामामि दत्तारम् ओम शांति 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 स्वाहा शान्त्याय तन्नमः भूस्वाहाग्नेयं भुवस्वाहा वायुवेदं सुवस्वाहा सूर्यायं भूर्भुवस्वाहा प्रजापतये तन्नमः अतेन मक्नुस्ताः हनुमतेन मक्नुस्ताः सरस्वतेन मक्नुस्ताः देवदेवताप्राप्याभिः पूर्वोक्तमङ्गलविशेषण विशिष्टाय मदा संकल्पप्रकारेण च होमान्ते पूर्णाहुतिं घोषयामि ओम एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश पूर्णाकृतिमुत्तमां जुहोति दर्भं वै पूर्णाकृतिः दर्भमेवाप्नोति अतोऽयं वै पूर्णाकृतिः यस्यामेव प्रतिष्ठति स्वाहा देवताभ्यै नमः ओम धारां ज्योतिर्मेधादाविवाहेशाहुविदे कृतस्य वा एकमेधाधारा मुष्टिं लोके विद्ममानोदित्वाच्यं लोके शोभाच्यं तेजोवधोद्धारादे दैवास्ते तेजो वरुन्धे लोकाभावेवधोद्धारा कामानेवावरुन्धे अग्नाष्टो लक्ष्मीर्सिंहाय इदं नमः देवसमितः प्रासामीति सर्वं श्री विष्णवे स्वाहा विष्णवे परमात्मने अग्नेय प्रथाराजे अस्मान् स्वान्देवयुराधित्वा योजस्वजुराणे नामोयष्टान्ते नमो मुक्तिं विधेमाग्नेये महामन्त्रहीनं क्रियाहीनं भक्तिहीनं दाशुनः यदन्तुया देवा परिपूर्णं दत्ते प्रायश्चित्तानि कर्मात्मकानि यावदेषां देशानां कृष्णानुस्मरणं परम् ओम श्रीकांताय कल्याणे हृदये तिनाम श्रीवेंकटनाथाय श्रीभागाय कांताय कल्याणे हृदये तिनाम श्रीवेंकटनाथाय श्रीभागाय नारायणाय सर्वाभ्योजनतात्मनः कर्पूरनीराञ्जनं दर्शयामि दिव्यज्योतिरक्षां धारयामि नमस्करोमि ओम आयुर्धा अग्ने अभिजोजुषाणो गतप्रदेका गतयोनिरेति गतं भेत्वा मधुचारगव्यं विदेवत्र विरक्षदादिमं श्रेर्वच्चस्यमायुष्यमानो ओग्यमावीधा
శోభామానం మహీదే ధాన్యం ధనం వశం బహుద్రలాభం తదం వత్సరం దీర్ఘమాయుః నమో నమో భవతజాజమానోన్నాగ్యగరుదామేత్యగ్రే భాగం దేవేభ్యో విదాత్యాన్విచంద్రమా ఆశ్రితి దీర్ఘమాయుః శతమానం భవతి శతాయ పురశతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి ఏతేషాం హరికృష్ణనామధేయ శర్మణః యజమానस्य కుటుంబस्य ఆయురారోగ్యతథా సిద్ధిరస్తు మనోవాంఛాఫల ఐశ్వర్యాభిసిద్ధిరస్తు తథాస్తు.